हरिः ओं जातवेदसे सुनभाम सोममराति यतो नितहाति वेदः स नः परिषदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारय नव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष्यबुद्वे बहुला नवरुवे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदसिन्धुन्ननावाद्युक्तादिवर्षे अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविततनूनां कृतनाजितगुं सहमानमुग्रमग्निकुं हुवेम परमहासदस्तात् तनः परिषदति दुर्गाणि विश्वाक्षामद्देवो मतिदुरितात्यग्निः प्रत्योषिकमेढ्यो अध्वरेषु सनात् स होता नव्यस्ससिः पाञ्चाग्ने तनुवं पिप्रयस्व सौभ्यं च सौभगमायुजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेमः नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकमिदमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्।